त्रये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। श्री गुरुभ्यो नमः। हरि ओम। पूज्यपादान् सश्रद्धं प्रणिपत्य पंडितवरेण्यान् मम मित्रान् अपि संप्रणम्य मम कृते प्रदत्तः विषयः मीमांसाशास्त्रे मीमांसकानाम् अभिमतानि मोक्षसाधनानि कानि इति विषयः। यद्यपि इदं तन्त्रवार्तिके नाम श्लोकवार्तिके व्याकरणाधिकरणे बहु निरूपितमिति अद्य अवगतं, परन्तु अत्र भाटदीपिकायां चतुर्थाध्याये विश्वजिदधिकरणे शम्भुभट्टिये प्रायः 5 पत्राणि कोटिरूपेण एतैः उक्तरीतिदिशा तत्र विस्तरेण लिखितमस्ति ग्रन्थे। तस्य संग्रहः मया यावत् शक्यते यावत् ज्ञातं तदत्र निरूपयितुं प्रयते। तत्र मीमांसकानां मोक्षः इत्युक्ते आत्यन्तिकदुःखनिवृत्तिर्वा अथवा आनन्दः वा इति कल्पपक्षद्वयमस्ति, तद् मनसि स्थापनीयं। तस्य साधनं किम् इति पृष्टे तत्र द्वेपि अस्ति। आनन्दप्राप्तिरपि अस्ति वा न वा इति विचारः अपि अस्ति। शास्त्रदीपिकायामपि तस्य निरूपणमस्ति। तत्र कर्मणा एव मोक्षः इति प्रसिद्धिः तत्र सर्वत्र मीमांसकानां मतरीत्या कर्मणा एव मोक्षः भवति इति श्रूयते सर्वत्र। परन्तु तेषां निरूपणं कर्मणा एव मोक्षः इत्युक्ते तत्र कर्म त्रिविधं भवति, निषिद्धं विहितमपि द्विविधं, नित्यं काम्यं च इति। तत्र निषिद्धकर्मणां त्यागेन तु दुरितानां सम्बन्धाभावः भवति, काम्यानां त्यागेन तु बन्धस्य संयोगः निवर्तते, नित्यानां कर्मणां करणे तु अर्जितदुरितस्य निवृत्तिः च भवति। यतः नित्यत्वं नाम अकरणे प्रत्यवायः पापजनक अदृष्टहानिः अनन्तरं इतोपि एकः कल्पः अस्ति तत्र। सत्यं अकरणे प्रत्यवायः इति अस्ति, करणेपि किञ्चिदिव प्राचीनस्य दुरितस्य निवृत्तिरिति अपि कल्पः तत्र अन्ततो गत्वा तस्य प्रतिपादनं कृतमस्ति। तमादाय एव इदानीम् उपपादनीयम्, अन्यथा तु अयं ग्रन्थः उपपादयितुं न शक्यते। तथा अस्ति एव, परन्तु दुरितस्य निवृत्तिः इति अपि तत्र सर्वेपि इच्छन्त्येव। अतः नित्यकर्मणां तु दुरितक्षयः फलम् इति तु तत्र निरूपितमस्ति तेषां मतरीत्या। एवं अभ्युदय फलगत कारणतावश्यक धर्मस्तु अस्ति एव इति कृत्वा एवं
अतः कारण इति तस्मात् इदानीं कर्मणैव हि संसिद्धिम् आस्तिकाः जनकादयः इति अस्ति। तत्र कर्मणा एव इति श्रूयते, एवं नान्यपन्थायनाय विद्यते इति तत्रापि अन्यः ज्ञानविषये अत्र कर्मणा एव इति श्रूयते। अतः मीमांसा तत्र द्वयोरपि एतादृश्योः श्रुतिस्मृत्योः व्यवस्थापनं कृत्वा ज्ञानकर्मसमुच्चयं वदन्ति मीमांसकाः। इदानीं तस्मात् तत्र बृहट्टीकागतं वार्तिकम् इदं तेषामेव प्रामाण्यम् अङ्गीकृत्य व्यवहारः कृतः तत्र सत्यम्। अदेव तत्र पुनः सन्देहः कुमारभट्टानं खलु वाक्यं तत् श्रुतिवाक्यं न खलु इति तस्य शङ्का अस्ति। अनुमीयते इति स्थितिरस्ति। तत् पश्यामः। तत्रापि गुरुजनः किञ्चित् योजयितुम् अहं यत्नं करोमि, पश्यामः। इदानीं तर्हि ज्ञानमपि साधनम्, अनन्तरं कर्म अपि साधनं, परन्तु कथं साधनं? यथा दर्शपूर्णमासयोः स्वर्गसाधनत्वं समुच्चित्य साधनत्वं वा, अथवा प्रयाजदर्शपूर्णमासयोः अङ्गाङ्गिभावस्सन् समुचित्यैव साधनं। तत्रापि समुच्चयः इत्युक्ते तथा वा अङ्गाङ्गिभावः युक्तः सन् तेषां साधनत्वं वा, अथवा समप्राधान्यं दर्शपूर्णमासयोः समप्राधान्यं षण्णां यागानां समप्राधान्यमस्ति तथा साधनत्वं वा इति प्रथमं विचारः कर्तव्यः। तदानीं तु यतैः उक्तरीत्या वस्तुतः समप्राधान्यम् इति एव मीमांसकानां विवक्षितमिति मन्ये। कुतः इत्युक्ते यथा दर्शपूर्णमासयोः षण्णां यागानां निरपेक्ष करणत्वं स्वर्गनिरूपितं करणत्वं श्रूयते, तस्मादेव ज्ञायते एतेषां षण्णां निरपेक्षसाधनत्वम् इति। तद्वत् अत्र ज्ञानकर्मणोः ज्ञानं कर्माङ्गम् अथवा ज्ञानं कर्मणः अङ्गं वा कर्म ज्ञानस्य वा अङ्गम् इत्यत्र किञ्चित् प्रमाणं नैव दृश्यते। तत्र यदि प्रमाणं भवद्भिः वेदान्तिभिः यदि दीयते च तत्र औपचारिकत्वं सम्पाद्य निरपेक्षत्वं सम्पादयितुं यदि यतन्ते तद् षण्णां यागानां समप्राधान्यमिति निरपेक्षसाधनत्वं नाम इदं सम्यक् समीचीनः अयं जिज्ञासा समीचीना। इत्युक्ते तत्र नाम इत्युक्ते एवम् एकम् उद्दिश्य एतेषां षण्णामपि करणत्वं निरूपितमस्ति, परन्तु प्रयाजस्य तथा नास्ति। स्वर्गनिरूपितसाधनत्वं इति शब्दः प्रधानमपेक्षे एतेषां षण्णामपि स्वातन्त्र्येण तत्र नाम अयमपि हेतुः स्वर्गं प्रति, अयमपि हेतुः अयमपि साक्षात् सम्बन्धः षण्णामपि वर्तते। इति नास्ति, मिलित्वा एव षण्णामपि समुचित्य साधनत्वमस्ति तथा अस्ति। अतः एकफलनिरूपितत्वम् अस्ति इति कृत्वा तद्वदत्रापि एकफलनिरूपितत्वं ज्ञानकर्मणोः साधनत्वं निरूप्यते। इदानीं तत्र जिज्ञासा सम्यक् समीचीनम्। आत्मज्ञानमित्येव यथा वेदान्तिनः तदेव प्रसिद्धम्, अन्यपन्थायनाय विद्यते आत्मज्ञानमिति। आत्मज्ञानं त्रिविधम् उक्तम् इति तत्र उच्यते।
तदेव उच्यते उच्यते अत्र अत्र तदेव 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 इदानीं सः विचारः अस्ति अत्र इदानीम् इतोपि एकः विचारः अन्ते कर्तव्यः अस्ति तद् इदानीमेव उद्घाटयामि आकाङ्क्षा आगता इति कृत्वा इदानीं ज्ञानकर्मणोर्मध्ये एकेन एकस्य बाधः वा अथवा द्वयोः परस्परं विकल्पो वा इति वक्तुं न शक्यते बाधविकल्पः बाधः कुत्र स्यात् अन्येन इदं कार्यं भवति चेत् अन्येन अन्यस्य बाधः स्यात् विकल्पः एकार्थस्तु विकल्पेरन् इति यदि अवान्तरकार्यम् एकं यदि स्यात् तर्हि विकल्पः स्यात् तादृशी स्थितिः नास्ति इति अग्रे तस्य निरूपणं स्वयमेव स्फुटीभविष्यति तस्मात् इदं मनसि स्थापनीयम् इदानीं न बाधोऽपि नास्ति विकल्पोऽपि नास्ति प्रसङ्गोऽपि नास्ति ज्ञानमपि अपेक्षते कर्म अपि अपेक्षते इत्येव स्थितिः मीमांसकानाम् अस्ति तत्र इदानीं ज्ञानं नाम कीदृशं ज्ञानम् इति पृष्टं यद् लौकिकं ज्ञानं नास्ति आत्मज्ञानमेव आत्मज्ञानं कीदृशम् त्रिविधम् आत्मज्ञानम् उक्तं तत्र समग्रवेदेषु त्रैविध्यं दृश्यते आत्मनः त्रैविध्यं दृश्यते निर्गुण आत्मा सगुण आत्मा एवं शरीरे विद्यमान संसारी आत्मा इति आत्मज्ञानं त्रिविधम् एवं सगुणात्मज्ञानम् अनन्तरं संसारी आत्मज्ञानं तत्र श्रुतिः प्रमाणम् इति आत्मज्ञानम् इति आत्मा तदेव उच्यते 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 इदानीं तत्र किम् इत्युक्ते अपहत् क्षणम् इत्येव उच्यते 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 श्रूयतां तत्र इदानीं प्रथमं भवति संसारी आत्मज्ञानम् इति यद् विवक्षितं तत्र श्रुत्या एव आत्मा वा अरे द्रष्टव्य श्रोतव्यो मंतव्यः इति श्रुत्या यद् विहितमस्ति आत्मज्ञानं सम्पादनीयमस्ति तद् आत्मज्ञानं किं रूपम् इत्युक्ते इदम् इत्युक्ते संसारी आत्मज्ञानं कर्तृत्व भोक्तृत्व जीवात्मज्ञानम् इत्येव भोक्तृज्ञानं कर्तृत्व समानाधिकरण भोक्तृत्व समानाधिकरणं यः आत्मा अस्ति समानाधिकरणः यः आत्मा एवं भोक्तृत्वविशिष्ट आत्मज्ञानम् इति इदानीम् अनन्तरं द्वितीयं यदस्ति द्वितीयम् आत्मज्ञानं तत्र सत्यकामः सत्यसङ्कल्पादि गुणविशिष्टः यः अस्ति तादृशः यः आत्मा गुणविशिष्टः आत्मा तादृशं ज्ञानं सम्पादनीयं तस्य किं फलम् इति जिज्ञासा अनन्तरं भवति विचारः एवं परन्तु अयम् ईश्वरः एव अयम् ईश्वर एव एवं एवं सत्यम् अपहत पाप्मा विजरः इति श्रुत्या ईश्वर एव ईश्वरात्मज्ञानं तृतीयः यः अस्ति तत्तु आत्मानम् उपासीत इति तत्र किमपि विशेषणं नैव श्रूयते अतः शुद्ध आत्मज्ञानं निर्गुणात्मज्ञानं तस्य किं किं फलमपि त्रैविध्यं फलेपि त्रैविध्यमस्ति तत्र क्रत्वर्थत्वं वा पुरुष तथा प्राक् एका श्रुतिरस्ति प्राक् श्रुतिरस्ति मम श्रुतिः सर्वम् इति उपक्रमे श्रुतिरस्ति अतः तत्र जीवः एव प्रकृतः इति कृत्वा जीवात्मनः एव उपस्थितिः जायते इति स्थितिरस्ति तत्र एवं तत्र फलं किम् इति पृष्टे प्रथमं यद् जीवात्मनः ज्ञानमिदस्ति तस्य फलं क्रत्वर्थत्वं वा तस्य पुरुषार्थत्वं वा अथवा किञ्चित् फलार्थत्वं वा इति जिज्ञासायां प्रथमस्य क्रत्वर्थत्वं फलार्थत्वं नाम तत् फलं नाम तत् किं मोक्षाख्यं फलम् इति आदाय तत्र फलार्थत्वम् इति व्यवहारः कृतः न तत् नाम परन्तु उपकारकत्वरूपं इदं स्वीकृत्यैव क्रतुत्वं नाम क्रतोपकारकत्वम् इति आदाय पुरुषार्थत्वं नाम तादृश पुरुषे तत्र किञ्चित् फलस्य नाम मोक्षाख्यं ब्रह्मरूपं फलमादाय ब्रह्मरूपफलमादाय फलार्थत्वम् इति उक्तं न तु अयं ब्रह्मभावः भवति इति अयम् अन्तिममादाय अन्तिमः इति तत्र मया तु ग्रन्थम् आधारीकृत्य ग्रन्थे विद्यमानम् उच्यते सत्यं शम्भुभट्टे विद्यमानं दृष्ट्वा मया उच्यते इति निर्दिष्टमस्ति अतः
इति शम्भुभट्टिः विद्यमानं वदन्नस्मि अहम्, अतएव अत्र प्रश्नस्तु जायते एव अयं प्रश्नः। एवम् एवम् ब्रह्माख्यम् एवम् इति अन्तिमपक्षः अस्ति। अतः प्रथमः पक्षस्तु इदानीं क्रत्वर्थत्वम् इति वक्तव्यं, क्रतोपकारकत्वम्। इदानीं परन्तु अत्र कर्मणि प्रवृत्त्यर्थत्वम् इति लौकिककर्मणि प्रवृत्त्यर्थत्वम् आत्मविवेकः नापेक्षते। आत्मनः आत्मविवेकं विनापि प्रवृत्तिः जायते इदानीं सर्वेषाम्। अतः इदं तु कुत्र वक्तव्यम् इत्युक्ते वैदिके कर्मणि एव। वैदिके कर्मण्यपि वृष्ट्यादिफलविषये नापेक्षते, परन्तु पारत्रिकफलोद्देशेन यदा कर्मानुष्ठानं भवति तर्हि आत्मा अन्यः शरीरम् अन्यत् इत्यादि विवेकः अपेक्षते इति कृत्वा आत्मज्ञानम् अपेक्षते। तदा तस्मात् कृतोपकारकत्वम् अस्य ज्ञानस्य कालान्तरभावी पारत्रिकफल उद्देशेन आमुष्मिकफलोद्देशेन क्रियमाण कर्मसु इदमपेक्षते इति जातं। द्वितीयम् इदं तत्र तादृश ईश्वरज्ञानं द्वितीयपक्षः। ईश्वरज्ञानम् आदाय ईश्वरज्ञानस्य किं फलम् इति पृष्टे इदं क्रतौ कोऽपि उपकारः नास्ति चेदपि तत्र उत्तरस्य भोगः लभ्यते इति तत्र भोगनिरूपणश्रुतिः वर्तते। तत् सा भ्रातृव्यं नाम सर्वं प्राप्नोति इति तत्र गत्वा रममाणः जक्षन् क्रीडन् रममाणः इति तत्र यद्यद् इष्यते तत् सर्वं लभ्यते तत्र इति सङ्कल्पमात्रेण सर्वं लभ्यते इति फलादिकं तत्र श्रूयते इति श्रूयते। अतः तादृशफलार्थत्वं तत्र तत्फलम् इति ईश्वरज्ञानं यदि लभ्यते चेत् तादृश पुरुषार्थत्वं तस्य उपासनम् एवम् उपासनात्मकज्ञानस्य तादृशफलार्थत्वम् अस्ति। कर्तृत्वं नास्ति, पुरुषार्थत्वमेव। द्वितीयकल्पः पुरुषार्थत्वमेव। एवम् एवं पुरुषार्थत्वमेव। तृतीयकल्पः भवति इदानीम् उक्तरीत्या निर्गुणात्मज्ञानस्य ब्रह्माख्यरूपं फलम्। इदमेव फलशब्देन मया उक्तं तत्र ग्रन्थे विद्यमानम्। तस्य फलार्थत्वं तर्हि तादृश निर्गुणात्मज्ञानस्य इदं यत् फलं तस्य मोक्षाख्यं फलम् इति श्रूयते। परन्तु इदानीम् अत्र जिज्ञासा भवेत्, इदानीं कर्मणः का अपेक्षा अस्ति? तत्र कर्मणः का अपेक्षा नाम कर्मणि प्रवृत्तिरेव न जायते खलु। तादृशम् अपरोक्ष आत्मतत्त्वज्ञानं यदा भवति तत्त्वप्रकाशः तेन भवति चेत् तर्हि कर्मणि का कथं प्रवृत्तिः? तदानीं गुरुचरणैरुक्तः इदानीं श्लोकः नाम बृहट्टीकायाम् उक्तः श्लोकः तत्र उद्धृतः। तत्र उच्यते पश्यतु, इदानीम् आत्मज्ञानं तु अपरोक्षः जाता तावता एतावता बन्धस्य मुक्तिः एता नैव मुक्तः बन्धमुक्तः न जातः। बन्धस्तु अस्ति, दुरितमस्ति, तस्य किं प्रतिबन्धकं? ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते अर्जुन इति झटिति स्मृतिम् उदाहृत्य तस्य भवति खलु इति जिज्ञासा स्यात्। परन्तु ज्ञानाग्नि सर्वकर्माणि इत्यत्र सर्वशब्देन सर्वशब्दस्य सङ्कोचः वेदान्ते उच्यते एव। यथा प्रारब्धकर्मणः तु भोगेनैव क्षयः इति वक्तव्यः। अन्येषाम् अनारब्धस्य सञ्चितस्य आगामिनि कर्मणाम् एव खलु निवर्तकत्वं वक्तव्यं। तर्हि अस्माभिरपि प्रारब्धस्य कर्मणः अस्ति एव, तर्हि बन्धस्य विद्यमानस्य बन्धस्य उत्तरत्र प्रवृत्तिः पुनः पुनः स्यात् इति आपत्तिः जायते एव। अतः कर्मसु प्रवृत्तिः न भवति इति वक्तुं न शक्यते। अवश्यं कर्मणि प्रवृत्तिर्जायते। पापं भविष्यति। पुनः रक्तबीजासुरवत् इदं भवत्येव। बन्धः अस्ति इत्युक्ते कर्तृत्वम् अस्ति एव इदानीम् इति देशीयां रीत्या इदम् अत्र वेदान्तिनां च मीमांसकानां च यदा अपरोक्ष आत्मतत्त्वज्ञानं
एवञ्च आत्मज्ञाने सति अज्ञाने निवृत्ते तत्त्वतः कर्तृत्वभोक्तृत्वादि बन्धः सर्वोऽपि निवर्तते अतः कर्तृत्वं न करोति कोऽपि क्लेशः नास्ति परन्तु ज्ञानं कर्तृत्वभोक्तृत्वादि वास्तवं आत्मविषयकं ज्ञानं नास्ति अतः तत् सम्पादितमिति अन्यत् एवं परन्तु कर्तृत्वादि बन्धनिवृत्त्यर्थं पुनः कर्म करणीयमस्ति अग्रे तस्य निरूपणं क्रियते सम्यक् तर्हि इदानीं किं जातं तर्हि कर्मणाम् अनन्तरं ज्ञानस्य च कथं सहकारित्वं जनकत्वं कथम् इति पृष्टे यदा ज्ञानं सम्पादयति आत्मतत्त्वज्ञानं तदानीं तस्य अभिमानः अपगच्छति शरीरे संसारे सर्वत्र प्रपञ्चे अभिमानः अपगच्छति यदा नित्याकर्मानुष्ठानं करोति दुरितसम्बन्धो न भवति प्राचीनदुरितानां निवृत्तिर्भवति एवमेव करोति यावत्पर्यन्तं कर्मक्षयः भवति अत्र प्रश्नं कुर्वन्ति इत्युक्ते कथं नाम काम्ये कथं निवृत्तिः निषिद्धकर्मणः सकाशात् कथं निवृत्तिः न फलेषु आसक्तिर्न भवति फलेषु निषिद्धकर्मसु रतिः न भवति अन्यथा तु अयमेव आक्षेपः आयाति मीमांसकानां मते निषिद्धकर्मणः सकाशात् कथं निवृत्तिः केनापि कर्तुं शक्यते वा इदम् अशक्यसम्पाद्यं न अवश्यं निषिद्धकर्मणः सकाशात् निवृत्तिरेव कस्य जायते सर्वेपि अल्पशक्तयः अल्पज्ञाः वर्तन्ते अतः निषिद्धकर्मसु प्रवृत्तिर्भवत्येव काम्यकर्मणि अपि भवत्येव रागः सर्वदा सर्वेषां भवत्येव कथं निवृत्तिः इति ज्ञानमस्ति सहकारी उपकारी ज्ञानमस्ति इति कृत्वा तत्र किं रागः न उत्पद्यते निषिद्धकर्मणि अपि रागः नास्ति रागाभावात् तत्र प्रवृत्तिर्नास्ति विवेकस्तु अस्ति तस्य सम्यक् विवेकः अस्ति अविवेकी नास्ति अतः किं करोति नित्यकर्मणि प्रवर्तते निष्कामकर्मणि करोति सकामकर्मणि प्रवृत्तिर्नास्ति इति कृत्वा तस्य मोक्षो जायते इति केवलं यदि अयम् आक्षेपः कदा स्यात् अस्माकं कथम् आक्षेपः गुरुजनः कथम् आक्षेपः प्रचलति इत्युक्ते पश्यन्तु कोटिः एवमस्ति इदानीं निषिद्धकर्मणः कर्तुं केन सामर्थ्यमेव नास्ति सर्वेपि अल्पज्ञाः अल्पशक्तयः इति कृत्वा प्रवृत्तिर्जायते एव तदर्थम् एवम् उपायं कुर्मः नाम प्रायश्चित्तकर्म कृत्वा तत् पापानां निवृत्तिं सम्पादयामः इति उच्यते चेत् तत्र आक्षेपं कुर्वन्ति कथं प्रायश्चित्तमपि कर्म एव तत्रापि सहस्र नाम दुरितानि उत्पद्यन्ते एव पुनः तत्र पुनः संसारः प्रवर्तते खलु तस्मात् एतादृशकर्मणां नाम अनिष्टकर्मणः सकाशात् निवृत्तिं सम्पादयितुं नैव शक्यते तस्मात् एतादृशः मोक्षः नैव सम्पादयितुं शक्यते इति आक्षेपं कुर्वन्ति तत्र समाधानम् उच्यते केवलकर्मणा यदि एवं मोक्षः इति उच्येत तर्हि अयम् आक्षेपः स्यात् परन्तु केवलकर्मणा मीमांसकैः मोक्षः नोच्यते ज्ञानसहितकर्मणा मोक्षः उच्यते इति कृत्वा अस्य आक्षेपस्य अवसरो नास्ति इति तदेव काम्यकर्म निषिद्धे च प्रवृत्तिवारणार्थं ज्ञानं उपयुज्यते नित्यकर्मसु यावज्जीवं कर्तव्यमेव तेन प्रत्यवायादिकं नास्ति प्राक्तनसञ्चितदुरितामपि दुरितमपि नश्यति प्रारब्धं यदा समाप्तं भवति उपभोगेन समाप्तं भवति तदा अग्रिमजन्म कारणम् इति एकम् आच्छाद्य वक्तव्यं पुण्यविषये न ज्ञायते विषये नित्यकर्मानुष्ठानेन समाप्तम् इति स्थितिरस्ति आच्छाद्ये वक्तव्यमिति उक्तं खलु तद् आच्छादनीयमेव पुण्यस्यापि रागपर्यन्तं कर्मजन्यत्वात् रागनाशे सति तत्र उत्पत्तिप्रदं खण्डितम् अयं नेचर् चेत् फलं भवेदेव तस्यापि वारणं मनेन कर्तुं न शक्यते ज्ञाने उत्पत्तिः अनन्तरकार्यजनकं कर्म अपि नास्ति इति न शक्यते रागपर्यन्तं कर्मजन्यत्वात् रागः भवेत् तत् मोक्षप्रदाम् इति इच्छया प्रयुज्यते
तदेव स्वाधीनं नास्ति तावदेव हे नैव भवति इति न भवति तदेव अकाले कृतवान् अल्पं कृतवान् तत्र दोषो नास्ति प्रत्यवायः नैव उत्पद्यते अकाले कृतवान् किञ्चित् सूर्योदयानन्तरं सन्ध्यावन्दनं कृतवान् 8 वादने तर्हि दोषो नास्ति तत् नित्यकर्म तत्र दोषो नास्ति एवञ्च ज्ञानकर्मसमुच्चयवादः एतादृशरीत्या मीमांसकैः स्वग्रन्थेषु यद्यपि इदं व्याकरणाधिकरणे गुरुचरणे इदानीम् उक्तं तत्र व्याकरणाधिकरणे श्लोकवार्तिके तत्र निरूपितमस्ति विस्तरेण अत्र तस्य सङ्ग्रहः शम्भुभट्टैः अत्र कृतः तमाधारीकृत्य किञ्चित् एवं सर्वम् इति तम् आधारीकृत्य अयं ग्रन्थः प्रवृत्तः अस्ति इदमुक्त्वा अहं मया अत्र विरम्यते अत्र गुरुचरणे कदाचित् यः मया किञ्चिदेकं वक्तव्यमासीत् विस्मृतं तत्र किम् इत्युक्ते तथा नास्ति इदम् अर्थवादः नास्ति अयम् अर्थवादो न तत्र यदा अन्तिमं नाम अस्माकं तत्र कार्यक्रमः नाम मम अध्ययनं यदा समाप्तं तदानीं गुरुचरणानाम् उपस्थितिः आसीत् तत्र किमपि न दातव्यं दक्षिणादिकं मया अपेक्षितं दक्षिणा नाम गुरुदक्षिणा इत्युक्ते इदं न का दक्षिणा इति एकं समीचीनं वचनम् अस्माकं सर्वेषाम् उद्बोधकं स्यात् इत्येतद्धिया मया उच्यते तत्र अहं तु शास्त्रं सर्वम् परम्परया मया अधीतमस्ति इयं अस्याः परम्परायाः विच्छेदः यथा न स्यात् तथा इदानीं मया आन्तं यः अधीत्य अन्यस्य उपदेशः कुर्यात् सोऽपि उपदेशं कुर्यात् तादृशाय शिष्याय कृते भवद्भिः पाठनीयः इति सा एव दक्षिणा मम अन्या न कापि दक्षिणा इति गुरुभिरुक्तं तत् स्मृत्वा अहं विरमामि नमस्कारः।